श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। चतुस्त्रिंशः सर्गः। चतुस्त्रिंशः सर्गः। रावणशङ्कानिवारणम्। रावणशङ्कानिवारणम्। तस्यास्तद्वचनं श्रुत्वा। तस्यास्तद्वचनं श्रुत्वा। हनुमान् हरियूथपः। हनुमान् हरियूथपः। तस्यास्तद्वचनं श्रुत्वा। तस्यास्तद्वचनं श्रुत्वा। हनुमान् हरियूथपः। हनुमान् हरियूथपः। दुःखादुःखाभिभूतायाः। दुःखादुःखाभिभूतायाः। सान्त्वमुत्तरमब्रवीत्। सान्त्वमुत्तरमब्रवीत्। दुःखादुःखाभिभूतायाः। दुःखादुःखाभिभूतायाः। सान्त्वमुत्तरमब्रवीत्। सान्त्वमुत्तरमब्रवीत्। तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूथपः दुःखादुःखाभिभूतायाः सान्त्वमुत्तरमब्रवीत्। अहं रामस्य सन्देशात्। अहं रामस्य सन्देशात्। देवी दूतस्तवागतः। देवी दूतस्तवागतः। अहं रामस्य सन्देशात्। अहं रामस्य सन्देशात्। देवी दूतस्तवागतः। देवी दूतस्तवागतः। वैदेही कुशली रामः। वैदेही कुशली रामः। त्वां च कौशलमब्रवीत्। त्वां च कौशलमब्रवीत्। वैदेही कुशली रामः। वैदेही कुशली रामः। त्वां च कौशलमब्रवीत्। त्वां च कौशलमब्रवीत्। अहं रामस्य सन्देशात् देवी दूतस्तवागतः। वैदेही कुशली रामः त्वां च कौशलमब्रवीत्। यो ब्राह्ममस्त्रं वेदांश्च। यो ब्राह्ममस्त्रं वेदांश्च। वेद वेदविदाम्बरः। वेद वेदविदाम्बरः। यो ब्राह्ममस्त्रं वेदांश्च। यो ब्राह्ममस्त्रं वेदांश्च। वेद वेदविदाम्बरः। वेद वेदविदाम्बरः। सत्त्वां दाशरथी रामः। सत्त्वां दाशरथी रामः। देवी कौशलमब्रवीत्। देवी कौशलमब्रवीत्। सत्त्वां दाशरथी रामः। सत्त्वां दाशरथी रामः। देवी कौशलमब्रवीत्। देवी कौशलमब्रवीत्। यो ब्राह्ममस्त्रं वेदांश्च वेद वेदविदाम्बरः। सत्त्वां दाशरथी रामः देवी कौशलमब्रवीत्। लक्ष्मणश्च महातेजाः। लक्ष्मणश्च महातेजाः। भर्तुस्तेऽनुचरप्रियः। भर्तुस्तेऽनुचरप्रियः। लक्ष्मणश्च महातेजाः। लक्ष्मणश्च महातेजाः। भर्तुस्तेऽनुचरप्रियः। भर्तुस्तेऽनुचरप्रियः। कृतवान् शोकसन्तप्तः। कृतवान् शोकसन्तप्तः। शिरसा तेऽभिवादनम्। शिरसा तेऽभिवादनम्। कृतवान् शोकसन्तप्तः। कृतवान् शोकसन्तप्तः। शिरसा तेऽभिवादनम्। शिरसा तेऽभिवादनम्। लक्ष्मणश्च महातेजाः भर्तुस्तेऽनुचरप्रियः। कृतवान् शोकसन्तप्तः। शिरसा ते विवादनम्। सा तयो कुशलं देवी। सा तयो कुशलम् देवी। निशम्य नरसिंहयोः। निशम्य नरसिंहयोः। सा तयो कुशलं देवी। सा तयो कुशलम् देवी। निशम्य नरसिंहयोः। निशम्य नरसिंहयोः। प्रीतिसम्भृष्ट सर्वाङ्गी। प्रीतिसम्भृष्ट सर्वाङ्गी। हनुमन्तम् अथाब्रवीत्। हनुमन्तम् अथाब्रवीत्। प्रीतिसम्भृष्ट सर्वाङ्गी। प्रीतिसम्भृष्ट सर्वाङ्गी। हनुमन्तम् अथाब्रवीत्। हनुमन्तम् अथाब्रवीत्। सा तयो कुशलम् देवी निशम्य नरसिंहयोः प्रीतिसम्भृष्ट सर्वाङ्गी हनुमन्तमथाब्रवीत्। कल्याणी बत गाथेयम्। कल्याणी बत गाथेयम्। लौकिकी प्रतिभाति मा। लौकिकी प्रतिभाति मा। कल्याणी बत गाथेयम्। कल्याणी बत गाथेयम्। लौकिकी प्रतिभाति मा। लौकिकी प्रतिभाति मा। एति जीवन्तमानन्दः। एति जीवन्तमानन्दः। नरं वर्षशतादपि। नरं वर्षशतादपि। एति जीवन्तमानन्दः। एति जीवन्तमानन्दः। नरं वर्षशतादपि। नरं वर्षशतादपि। कल्याणी बत गाथेयम् लौकिकी प्रतिभाति मा। एति जीवन्तमानन्दः नरं वर्षशतादपि। तया समागते तस्मिन्। तया समागते तस्मिन्। प्रीतिरुत्पादिताद्भुता। प्रीतिरुत्पादिताद्भुता। तया समागते तस्मिन्। तया समागते तस्मिन्। प्रीतिरुत्पादिताद्भुता। प्रीतिरुत्पादिताद्भुता। परस्परेण चालापम्। परस्परेण चालापम्। विश्वस्तौ तौ प्रचक्रतुः। विश्वस्तौ तौ प्रचक्रतुः। परस्परेण चालापम्। परस्परेण चालापम्। विश्वस्तौ तौ प्रचक्रतुः। विश्वस्तौ तौ प्रचक्रतुः। तया समागते तस्मिन् प्रीतिरुत्पादिताद्भुता। परस्परेण चालापम् विश्वस्तौ तौ प्रचक्रतुः। तस्यास्तद्वचनं श्रुत्वा। तस्यास्तद्वचनं श्रुत्वा। हनुमान् हरियूथपः। हनुमान् हरियूथपः। तस्यास्तद्वचनं श्रुत्वा। तस्यास्तद्वचनं श्रुत्वा। हनुमान् हरियूथपः। हनुमान् हरियूथपः। सीताया शोकदीनायाः। सीताया शोकदीनायाः। समीपमुपचक्रमे। समीपमुपचक्रमे। सीताया शोकदीनायाः। सीताया शोकदीनायाः। समीपमुपचक्रमे। समीपमुपचक्रमे। तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूथपः सीताया शोकदीनायाः समीपमुपचक्रमे। यथा यथा समीपं स। यथा यथा समीपं स। हनुमान् उपसर्पति। हनुमान् उपसर्पति। यथा यथा समीपं स। यथा यथा समीपं स। हनुमान् उपसर्पति। हनुमान् उपसर्पति। तथा तथा रावणं सा। तथा तथा रावणं सा। तं सीता परिशङ्कते। तं सीता परिशङ्कते। तथा तथा रावणं सा। तथा तथा रावणं सा। तं सीता परिशङ्कते। तं सीता परिशङ्कते। यथा यथा समीपं स हनुमानुपसर्पति तथा तथा रावणं सा तं सीता परिशङ्कते। अहो धिग्दुष्कृतमिदम्। अहो धिग्दुष्कृतमिदम्। कथितं हि यदस्य मे। कथितं हि यदस्य मे। अहो धिग्दुष्कृतमिदम्। अहो धिग्दुष्कृतमिदम्। कथितं हि यदस्य मे। कथितं हि यदस्य मे। रूपान्तरमुपागम्य। रूपान्तरमुपागम्य। स एवायं। एवायं हि रावणः। स एवायं हि रावणः। रूपान्तरमुपागम्य। रूपान्तरमुपागम्य। स एवायं हि रावणः। स एवायं हि रावणः। अहो दिग्दुष्कृतमिदम् कथितं हि यदस्य मे। रूपान्तरमुपागम्य स एवायं हि रावणः। तामशोकस्य शाखां सा। तामशोकस्य शाखां सा। विमुक्त्वा शोककर्षिता। विमुक्त्वा शोककर्षिता। तामशोकस्य शाखां सा। तामशोकस्य शाखां सा। विमुक्त्वा शोककर्षिता। विमुक्त्वा शोककर्षिता। तस्यामेवानवद्याङ्गी। तस्यामेवानवद्याङ्गी। धरण्यां समुपाविशत्। धरण्यां समुपाविशत्। तस्यामेवानवद्याङ्गी। तस्यामेवानवद्याङ्गी। धरण्यां समुपाविशत्। धरण्यां समुपाविशत्। कामशोकस्य शाखां सा विमुक्त्वा शोककर्षिता। तस्यामेवानवद्याङ्गी धरण्यां समुपाविशत्। हनुमानपि दुःखार्ताम्। हनुमानपि दुःखार्ताम्। तां दृष्ट्वा भयमोहिताम्। तां दृष्ट्वा भयमोहिताम्। हनुमानपि दुःखार्ताम्। हनुमानपि दुःखार्ताम्। तां दृष्ट्वा भयमोहिताम्। तां दृष्ट्वा भयमोहिताम्। अवन्दत महाबाहुः। अवन्दत महाबाहुः। ततस्तां जनकात्मजाम्। ततस्तां जनकात्मजाम्। अवन्दत महाबाहुः। अवन्दत महाबाहुः। ततस्तां जनकात्मजाम्। ततस्तां जनकात्मजाम्। हनुमानपि दुःखार्तां तां दृष्ट्वा भयमोहिताम्। अवन्दत महाबाहुः ततस्तां जनकात्मजाम्। सा चैनं भयवित्रस्ता। सा चैनं भयवित्रस्ता। भूयो नैवाभ्युदैक्षत। भूयो नैवाभ्युदैक्षत। सा चैनं भयवित्रस्ता। सा चैनं भयवित्रस्ता। भूयो नैवाभ्युदैक्षत। भूयो नैवाभ्युदैक्षत। तं दृष्ट्वा वन्दमानं तु। तं दृष्ट्वा वन्दमानं तु। सीता शशिनिभानना। सीता शशिनिभानना। तं दृष्ट्वा वन्दमानं तु। तं दृष्ट्वा वन्दमानं तु। सीता शशिनिभानना। सीता शशिनिभानना। सा चैनं भयवित्रस्ता भूयो नैवाभ्युदैक्षत। तं दृष्ट्वा वन्दमानं तु सीता शशिनिभानना। अब्रवीदीर्घमुच्छ्वस्य। अब्रवीदीर्घमुच्छ्वस्य। वानरं मधुरस्वरा। वानरं मधुरस्वरा। अब्रवीदीर्घमुच्छ्वस्य। अब्रवीदीर्घमुच्छ्वस्य। वानरं मधुरस्वरा। वानरं मधुरस्वरा। मायां प्रविष्टो मायावी। मायां प्रविष्टो मायावी। यदि त्वं रावणस्वयं। यदि त्वं रावणस्वयं। मायां प्रविष्टो मायावी। मायां प्रविष्टो मायावी। यदि त्वं रावणस्वयं। यदि त्वं रावणस्वयम्। अब्रवीदीर्घमुच्छ्वस्य वानरं मधुरस्वरा। मायां प्रविष्टो मायावी यदि त्वं रावणस्वयम्। उत्पादयसि मे भूयः। उत्पादयसि मे भूयः। सन्तापं तन्न शोभनम्। सन्तापं तन्न शोभनम्। उत्पादयसि मे भूयः। उत्पादयसि मे भूयः। सन्तापं तन्न शोभनम्। सन्तापं तन्न शोभनम्। स्वं परित्यज्य रूपं यः। स्वं परित्यज्य रूपं यः। परिव्राजकरूपधृत्। परिव्राजकरूपधृत्। स्वं परित्यज्य रूपं यः। स्वं परित्यज्य रूपं यः। परिव्राजकरूपधृत्। परिव्राजकरूपधृत्। उत्पादयसि मे भूयः सन्तापं तन्न शोभनम्। स्वं परित्यज्य रूपं यः। परिव्राजकरूपधृत्। जनस्थाने मया दृष्टः। जनस्थाने मया दृष्टः। त्वं स एवासि रावणः। त्वं स एवासि रावणः। जनस्थाने मया दृष्टः। जनस्थाने मया दृष्टः। त्वं स एवासि रावणः। त्वं स एवासि रावणः। उपवासकृशां दीनां। उपवासकृशां दीनां। कामरूपनिशाचर। कामरूपनिशाचर। उपवासकृशां दीनां। उपवासकृशां दीनां। कामरूपनिशाचर। कामरूपनिशाचर। जनस्थाने मया दृष्टः। त्वं स एवासि रावणः। उपवासकृशां दीनां। कामरूपनिशाचर। सन्तापयसि मां भूयः। सन्तापयसि मां भूयः। सन्तप्तां तन्न शोभनम्। सन्तप्तां तन्न शोभनम्। सन्तापयसि मां भूयः। सन्तापयसि मां भूयः। सन्तप्तां तन्न शोभनम्। सन्तप्तां तन्न शोभनम्। अथवा नैतदेवं हि। अथवा नैतदेवं हि। यन्मया परिशङ्कितम्। यन्मया परिशङ्कितम्। अथवा नैतदेवं हि। अथवा नैतदेवं हि। यन्मया परिशङ्कितम्। यन्मया परिशङ्कितम्। सन्तापयसि मां भूयः। सन्तप्तां तन्न शोभनम्। अथवा नैतदेवं हि। यन्मया परिशङ्कितम्। मनसो हि मम प्रीतिः। मनसो हि मम प्रीतिः। उत्पन्ना तव दर्शनात्। उत्पन्ना तव दर्शनात्। मनसो हि मम प्रीतिः। मनसो हि मम प्रीतिः। उत्पन्ना तव दर्शनात्। उत्पन्ना तव दर्शनात्। यदि रामस्य दूतस्त्वं। यदि रामस्य दूतस्त्वं। आगतो भद्रमस्तु ते। आगतो भद्रमस्तु ते। यदि रामस्य दूतस्त्वं। यदि रामस्य दूतस्त्वं। आगतो भद्रमस्तु ते। आगतो भद्रमस्तु ते। मनसो हि मम प्रीतिः। उत्पन्ना तव दर्शनात्। यदि रामस्य दूतस्त्वम्। आगतो भद्रमस्तु ते। पृच्छामि त्वां हरिश्रेष्ठ। पृच्छामि त्वां हरिश्रेष्ठ। प्रिया रामकथा हि मे। प्रिया रामकथा हि मे। पृच्छामि त्वां हरिश्रेष्ठ। पृच्छामि त्वां हरिश्रेष्ठ। प्रिया रामकथा हि मे। प्रिया रामकथा हि मे। गुणान् रामस्य कथय। गुणान् रामस्य कथय। प्रियस्य मम वानर। प्रियस्य मम वानर। गुणान् रामस्य कथय। गुणान् रामस्य कथय। प्रियस्य मम वानर। प्रियस्य मम वानर। पृच्छामि त्वां हरिश्रेष्ठ। प्रिया रामकथा हि मे। गुणान् रामस्य कथय। प्रियस्य मम वानर। चित्तं हरसि मे सौम्य। चित्तं हरसि मे सौम्य। नदीकूलं यथारयः। नदीकूलं यथारयः। चित्तं हरसि मे सौम्य। चित्तं हरसि मे सौम्य। नदीकूलं यथारयः। नदीकूलं यथारयः। अहो स्वप्नस्य सुखता। अहो स्वप्नस्य सुखता। याहमेवं चिराहृता। याहमेवं चिराहृता। अहो स्वप्नस्य सुखता। अहो स्वप्नस्य सुखता। याहमेवं चिराहृता। याहमेवं चिराहृता। चित्तं हरसि मे सौम्य। नदीकूलं यथारयः। अहो स्वप्नस्य सुखता। याहमेवं चिराहृता। प्रेषितं नाम पश्यामि। प्रेषितं नाम पश्यामि। राघवेण वनौकसम्। राघवेण वनौकसम्। प्रेषितं नाम पश्यामि। प्रेषितं नाम पश्यामि। राघवेण वनौकसम्। राघवेण वनौकसम्। वनौकसम्। स्वप्नेऽपि यद्यहं वीरं स्वप्नेऽपि यद्यहं वीरम् राघवं सह लक्ष्मणं। राघवं सह लक्ष्मणम्। स्वप्नेऽपि यद्यहं वीरं स्वप्नेऽपि यद्यहं वीरम् राघवं सह लक्ष्मणं। राघवं सह लक्ष्मणम्। प्रेषितं नाम पश्यामि राघवेण वनौकसम्। स्वप्नेऽपि यद्यहं वीरम् राघवं सह लक्ष्मणम्। पश्येयं नावसीदेयं पश्येयं नावसीदेयम् स्वप्नोऽपि मम मत्सरी। स्वप्नोऽपि मम मत्सरी। पश्येयं नावसीदेयं पश्येयं नावसीदेयम् स्वप्नोऽपि मम मत्सरी। स्वप्नोऽपि मम मत्सरी। नाहं स्वप्नमिमं मन्ये नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरम्। स्वप्ने दृष्ट्वा हि वानरम्। नाहं स्वप्नमिमं मन्ये नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरम्। स्वप्ने दृष्ट्वा हि वानरम्। पश्येयं नावसीदेयम् स्वप्नोऽपि मम मत्सरी। नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरम्। न शक्योऽभ्युदय प्राप्तुम् न शक्योऽभ्युदय प्राप्तुम् प्राप्तश्चाभ्युदयो मम। प्राप्तश्चाभ्युदयो मम। न शक्योऽभ्युदय प्राप्तुम् न शक्योऽभ्युदय प्राप्तुम् प्राप्तश्चाभ्युदयो मम। प्राप्तश्चाभ्युदयो मम। किं नु स्याच्चित्तमोहोऽयम् किं नु स्याच्चित्तमोहोऽयम् भवेद्वातगतिस्त्वियम्। भवेद्वातगतिस्त्वियम्। किं नु स्याच्चित्तमोहोऽयम् किं नु स्याच्चित्तमोहोऽयम् भवेद्वातगतिस्त्वियम्। भवेद्वातगतिस्त्वियम्। न शक्योऽभ्युदय प्राप्तुम् प्राप्तश्चाभ्युदयो मम। किं नु स्याच्चित्तमोहोऽयम् भवेद्वातगतिस्त्वियम्। उन्मादजो विकारो वा उन्मादजो विकारो वा स्यादियं मृगतृष्णिका। स्यादियं मृगतृष्णिका। उन्मादजो विकारो वा उन्मादजो विकारो वा स्यादियं मृगतृष्णिका। स्यादियं मृगतृष्णिका। अथवा नायमुन्मादः अथवा नायमुन्मादः मोहोऽप्युन्मादलक्षणः। मोहोऽप्युन्मादलक्षणः। उन्मादजो विकारो वा स्यादियं मृगतृष्णिका। अथवा नायमुन्मादः मोहोऽप्युन्मादलक्षणः। सम्बुध्ये चाहमात्मानं सम्बुध्ये चाहमात्मानम् इमं चापि वनौकसम्। इमं चापि वनौकसम्। सम्बुध्ये चाहमात्मानं सम्बुध्ये चाहमात्मानम् इमं चापि वनौकसम्। इमं चापि वनौकसम्। इत्येवं बहुधा सीता इत्येवं बहुधा सीता सम्प्रधार्य बलाबलम्। सम्प्रदाय बलाबलम्। इत्येवं बहुधा सीता इत्येवं बहुधा सीता सम्प्रधार्य बलाबलम्। सम्प्रदाय बलाबलम्। सम्बुध्ये चाहमात्मानम् इमं चापि वनौकसम्। इत्येवं बहुधा सीता सम्प्रदाय बलाबलम्। रक्षसां कामरूपत्वान् रक्षसां कामरूपत्वान् मेने तं राक्षसाधिपम्। मेने तं राक्षसाधिपम्। रक्षसां कामरूपत्वान् रक्षसां कामरूपत्वान् मेने तं राक्षसाधिपम्। मेने तं राक्षसाधिपम्। एतां बुद्धिं तदा कृत्वा एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा। सीता सा तनुमध्यमा। एतां बुद्धिं तदा कृत्वा एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा। सीता सा तनुमध्यमा। रक्षसां कामरूपत्वान् मेने तं राक्षसाधिपम्। एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा। न प्रतिव्याजहाराथ न प्रतिव्याजहाराथ। वानरं जनकात्मजा। वानरं जनकात्मजा। न प्रतिव्याजहाराथ। न प्रतिव्याजहाराथ। वानरं जनकात्मजा। वानरं जनकात्मजा। सीतायाश्चिन्तितं बुद्ध्वा। सीतायाश्चिन्तितं बुद्ध्वा। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। सीतायाश्चिन्तितं बुद्ध्वा। सीतायाश्चिन्तितं बुद्ध्वा। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। न प्रतिव्याजहाराथ वानरं जनकात्मजा। सीतायाश्चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः। श्रोत्रानुकूलैर्वचनैः। श्रोत्रानुकूलैर्वचनैः। तदा तां सम्प्रहर्षयत्। तदा तां सम्प्रहर्षयत्। श्रोत्रानुकूलैर्वचनैः। श्रोत्रानुकूलैर्वचनैः। तदा तां सम्प्रहर्षयत्। तदा तां सम्प्रहर्षयत्। आदित्य इव तेजस्वी। आदित्य इव तेजस्वी। लोककान्तः शशी यथा। लोककान्तः शशी यथा। आदित्य इव तेजस्वी। आदित्य इव तेजस्वी। लोककान्तः शशी यथा। लोककान्तः शशी यथा। श्रोत्रानुकूलैर्वचनैः तदा तां सम्प्रहर्षयत्। आदित्य इव तेजस्वी लोककान्तः शशी यथा। राजा सर्वस्य लोकस्य। राजा सर्वस्य लोकस्य। देवो वैश्रवणो यथा। देवो वैश्रवणो यथा। राजा सर्वस्य लोकस्य। राजा सर्वस्य लोकस्य। देवो वैश्रवणो यथा। देवो वैश्रवणो यथा। विक्रमेणोपपन्नश्च। विक्रमेणोपपन्नश्च। यथा विष्णुर्महायशाः। यथा विष्णुर्महायशाः। विक्रमेणोपपन्नश्च। विक्रमेणोपपन्नश्च। यथा विष्णुर्महायशाः। यथा विष्णुर्महायशाः। राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा। विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः। सत्यवादी मधुरवाग्। सत्यवादी मधुरवाग्। देवो वाचस्पतिर्यथा। देवो वाचस्पतिर्यथा। सत्यवादी मधुरवाग्। सत्यवादी मधुरवाग्। देवो वाचस्पतिर्यथा। देवो वाचस्पतिर्यथा। रूपवान् सुभगः श्रीमान्। रूपवान् सुभगः श्रीमान्। कन्दर्प इव मूर्तिमान्। कन्दर्प इव मूर्तिमान्। रूपवान् सुभगः श्रीमान्। रूपवान् सुभगः श्रीमान्। कन्दर्प इव मूर्तिमान्। कन्दर्प इव मूर्तिमान्। सत्यवादी मधुरवाग् देवो वाचस्पतिर्यथा। रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान्। स्थानक्रोधप्रहर्ता च। स्थानक्रोधप्रहर्ता च। श्रेष्ठो लोके महारथः। श्रेष्ठो लोके महारथः। स्थानक्रोधप्रहर्ता च। स्थानक्रोधप्रहर्ता च। श्रेष्ठो लोके महारथः। श्रेष्ठो लोके महारथः। बाहुच्छायाम् अवष्टब्धः। बाहुच्छायाम् अवष्टब्धः। यस्य लोको महात्मनः। यस्य लोको महात्मनः। बाहुच्छायाम् अवष्टब्धः। बाहुच्छायाम् अवष्टब्धः। यस्य लोको महात्मनः। यस्य लोको महात्मनः। स्थानक्रोधप्रहर्ता च श्रेष्ठो लोके महारथः। बाहुच्छायाम् अवष्टब्धः यस्य लोको महात्मनः। अपकृष्याश्रमपदात्। अपकृष्याश्रमपदात्। मृगरूपेण राघवम्। मृगरूपेण राघवम्। अपकृष्याश्रमपदात्। अपकृष्याश्रमपदात्। मृगरूपेण राघवम्। मृगरूपेण राघवम्। शून्ये येनापनीतासि। शून्ये येनापनीतासि। उपनीतासि। तस्य द्रक्ष्यसि यत्फलम्। तस्य द्रक्ष्यसि यत्फलम्। शून्ये येनापनीतासि। शून्ये येनापनीतासि। तस्य द्रक्ष्यसि यत्फलम्। तस्य द्रक्ष्यसि यत्फलम्। अपकृष्यासमपदा मृगरूपेण राघवम्। शून्ये येनापनीतासि तस्य द्रक्ष्यसि यत्फलम्। न चिराद्रावणं सङ्ख्ये। न चिराद्रावणं सङ्ख्ये। यो वधिष्यति वीर्यवान्। यो वदिष्यति वीर्यवान्। न चिराद्रावणं सङ्ख्ये। न चिराद्रावणं सङ्ख्ये। यो वधिष्यति वीर्यवान्। यो वदिष्यति वीर्यवान्। रोषप्रमुक्तैरिषुभिः। रोषप्रमुक्तैरिषुभिः। ज्वलद्भिरिव पावकैः। ज्वलद्भिरिव पावकैः। रोषप्रमुक्तैरिषुभिः। रोषप्रमुक्तैरिषुभिः। ज्वलद्भिरिव पावकैः। ज्वलद्भिरिव पावकैः। न चिराद्रावणं सङ्ख्ये यो वदिष्यति वीर्यवान्। रोषप्रमुक्तैरिषुभिः ज्वलद्भिरिव पावकैः। तेनाहं प्रेषितो दूतः। तेनाहं प्रेषितो दूतः। त्वत्सकाशमिहागतः। त्वत्सकाशमिहागतः। तेनाहं प्रेषितो दूतः। तेनाहं प्रेषितो दूतः। त्वत्सकाशमिहागतः। त्वत्सकाशमिहागतः। त्वद्वियोगेन दुःखार्तः। त्वद्वियोगेन दुःखार्तः। स त्वां कौशलमब्रवीत्। स त्वां कौशलमब्रवीत्। त्वद्वियोगेन दुःखार्तः। त्वद्वियोगेन दुःखार्तः। स त्वां कौशलमब्रवीत्। स त्वां कौशलमब्रवीत्। तेनाहं प्रेषितो दूतः त्वत्सकाशमिहागतः। त्वद्वियोगेन दुःखार्तः स त्वां कौशलमब्रवीत्। लक्ष्मणश्च महातेजाः। लक्ष्मणश्च महातेजाः। सुमित्रानन्दवर्धनः। सुमित्रानन्दवर्धनः। लक्ष्मणश्च महातेजाः। लक्ष्मणश्च महातेजाः। सुमित्रानन्दवर्धनः। सुमित्रानन्दवर्धनः। अभिवाद्य महाबाहुः। अभिवाद्य महाबाहुः। स त्वां कौशलमब्रवीत्। स त्वां कौशलमब्रवीत्। अभिवाद्य महाबाहुः। अभिवाद्य महाबाहुः। स त्वां कौशलमब्रवीत्। स त्वां कौशलमब्रवीत्। लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। अभिवाद्य महाबाहुः स त्वां कौशलमब्रवीत्। रामस्य च सखा देवी। रामस्य च सखा देवी। सुग्रीवो नाम वानरः। सुग्रीवो नाम वानरः। रामस्य च सखा देवी। रामस्य च सखा देवी। सुग्रीवो नाम वानरः। सुग्रीवो नाम वानरः। राजा वानरमुख्यानां। राजा वानरमुख्यानां। स त्वां कौशलमब्रवीत्। स त्वां कौशलमब्रवीत्। राजा वानरमुख्यानां। राजा वानरमुख्यानां। स त्वां कौशलमब्रवीत्। स त्वां कौशलमब्रवीत्। रामस्य च सखा देवी सुग्रीवो नाम वानरः। राजा वानरमुख्यानां स त्वां कौशलमब्रवीत्। नित्यं स्मरति ते रामः। नित्यं स्मरति ते रामः। स सुग्रीवः स लक्ष्मणः। स सुग्रीवः स लक्ष्मणः। नित्यं स्मरति ते रामः। नित्यं स्मरति ते रामः। स सुग्रीवः स लक्ष्मणः। स सुग्रीवः स लक्ष्मणः। दिष्ट्या जीवसि वैदेही। दिष्ट्या जीवसि वैदेही। राक्षसी वशमागता। राक्षसी वशमागता। दिष्ट्या जीवसि वैदेही। दिष्ट्या जीवसि वैदेही। राक्षसी वशमागता। राक्षसी वशमागता। नित्यं स्मरति ते रामः स सुग्रीवः स लक्ष्मणः। दिष्ट्या जीवसि वैदेही राक्षसी वशमागता। न चिराद्रक्ष्यसे रामं न चिराद्रक्ष्यसे रामम् लक्ष्मणं च महाबलम्। लक्ष्मणं च महाबलम्। न चिराद्रक्ष्यसे रामं न चिराद्रक्ष्यसे रामम् लक्ष्मणं च महाबलम्। लक्ष्मणं च महाबलम्। मध्ये वानरकोटीनां मध्ये वानरकोटीनां सुग्रीवं चामितौजसम्। सुग्रीवं चामितौजसम्। मध्ये वानरकोटीनां मध्ये वानरकोटीनां सुग्रीवं चामितौजसम्। सुग्रीवं चामितौजसम्। न चिराद्रक्ष्यसे रामं लक्ष्मणं च महाबलम्। मध्ये वानरकोटीनां सुग्रीवं चामितौजसम्। अहं सुग्रीवसचिवः अहं सुग्रीवसचिवः हनुमान् नाम वानरः। हनुमान् नाम वानरः। अहं सुग्रीवसचिवः अहं सुग्रीवसचिवः हनुमान् नाम वानरः। हनुमान् नाम वानरः। प्रविष्टो नगरीं लङ्कां प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिम्। लङ्कयित्वा महोदधिम्। प्रविष्टो नगरीं लङ्कां प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिम्। लङ्कयित्वा महोदधिम्। अहं सुग्रीवसचिवः हनुमान् नाम वानरः। प्रविष्टो नगरीं लङ्कां लङ्कयित्वा महोदधिम्। कृत्वा मूर्ध्नि पदन्यासं कृत्वा मूर्ध्नि पदन्यासं रावणस्य दुरात्मनः। रावणस्य दुरात्मनः। कृत्वा मूर्ध्नि पदन्यासं कृत्वा मूर्ध्नि पदन्यासं रावणस्य दुरात्मनः। रावणस्य दुरात्मनः। त्वां द्रष्टुमुपयातोऽहम् त्वां द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम्। समाश्रित्य पराक्रमम्। त्वां द्रष्टुमुपयातोऽहम् त्वां द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम्। समाश्रित्य पराक्रमम्। कृत्वा मूर्ध्नि पदन्यासं रावणस्य दुरात्मनः। त्वां द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम्। नाहमस्मि तथा देवी नाहमस्मि तथा देवी यथा मामवगच्छसि। यथा मामवगच्छसि। नाहमस्मि तथा देवी नाहमस्मि तथा देवी यथा मामवगच्छसि। यथा मामवगच्छसि। विशङ्का त्यज्यतामेषा विशङ्का त्यज्यतामेषा श्रद्धस्त्ववदतो मम। श्रद्धस्ववदतो मम। विशङ्का त्यज्यतामेषा विशङ्का त्यज्यतामेषा श्रद्धस्त्ववदतो मम। श्रद्धस्ववदतो मम। नाहमस्मि तथा देवी यथा मामवगच्छसि। विशङ्का त्यज्यतामेषा श्रद्धस्ववदतो मम। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रावणशङ्कानिवारणं नाम रावणशङ्कानिवारणं नाम चतुस्त्रिंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।